ईश्वर परमकृष्ण सच्चिदानंद विग्रह अनादिरादिर्गोविंद सर्वकारणकारणं चिन्तामणि प्रकरसद्मसुकल्पवृक्ष लक्षावृतेषु सुरभिरभिपालयन्तं लक्ष्मीसहस्रशतसंभ्रमसेव्यमानं गोविन्दमादिपुरुषं तमहं भजामि। वेणुं क्वनन्तमरविन्ददलायताक्षं बर्हावतं समसितं बुधसुन्दराङ्गं कन्दर्पकोटिकमनीयविशेषशोभं गोविन्दमादिपुरुषं तमहं भजामि। आलोलचन्द्रकलसत्वनमाल्यवंशी रत्नाङ्गदं प्रणयकेलिकलाविलासं श्यामं त्रिभङ्गललितं नियतप्रकाशं गोविन्दमादिपुरुषं तमहं भजामि। अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मयसदुज्ज्वलविग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि। अद्वैतमच्युतम् अनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तो गोविन्दमादिपुरुषं तमहं भजामि। पन्तास्तु कोटिशतवत्सरसम्प्रगम्यो वायोरतापि मनसो मुनिपुङ्गवानां सोऽप्यस्ति यत्प्रपदसिम्न्यविचिन्त्य तत्त्वे गोविन्दमादिपुरुषं तमहं भजामि। एकोऽप्यसो रचयितुं जगदण्डकोटि यच्चक्तिरस्ति जगदण्डचयाय दन्तः अण्डान्तरस्थपरमाणुचयान्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि। यद्भावभावितधियो मनुजास्तथैव सम्प्राप्य रूपमहिमासनयानभूषा सूक्तैर्यमेव निगमप्रथितैस्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि। आनन्दचिन्मयरसप्रतिभाविताभिस्ताभिर्ययेव निजरूपतया कलाभिः गोलोक एव निवसत्यखिलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि। प्रेमाञ्जनच्चुरितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्त्य गुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि। रामादिमूर्तिषु कलानियमेन तिष्ठन् नानावतारमकरोद्भुवनेषु किन्तु कृष्ण स्वयं समभवत् परमापुमान्यो गोविन्दमादिपुरुषं तमहं भजामि। यस्य प्रभा प्रभवतो जगदण्डकोटि कोटिष्वशेषवसुतातिविभूतिभिन्नं तदब्रह्मनिष्कलमनन्तमशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि।
माया हि यस्य जगदण्डशतानि सूते त्रैगुण्यतद्विषयभेदवितायमाना सत्त्वावलम्बिपरसत्त्वं विशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि। आनन्दचिन्मयरसात्मतया मनस्सु यः प्राणिनां प्रतिफलं स्मरतामुपेत्य लीलायुतेन भुवनानि जयत्रजस्रं गोविन्दमादिपुरुषं तमहं भजामि। गोलोकनाम्नि जदाम्नि तले च तस्य देवी महेशहरिधामसुतेषु तेषु ते ते प्रभावनिचया विहिताश्च येन गोविन्दमादिपुरुषं तमहं भजामि। सृष्टिस्थितिप्रलयसाधनशक्तिरेका छायेव यस्य भुवनानि विभर्ति दुर्गा इच्छानरूपमपि यस्य च चेष्टते सा गोविन्दमादिपुरुषं तमहं भजामि। क्षीरं यथा दधिविकारविशेषयोगात् सञ्जायते न हि ततः पृथगस्ति हेतुः यः शम्भुतामपि तथा समुपैति कार्यात् गोविन्दमादिपुरुषं तमहं भजामि। दीपार्चिरेव हि दशान्तरमाभुपेत्य दीपायते विवृत्तहेतुसमानधर्मा यस्तादृगेवै च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि। यः कारणेन भजले भजति स्म योग निद्रामनन्तजगदण्डसरोमकूप आधारशक्तिमवलम्ब्य परां स्वमूर्ति गोविन्दमादिपुरुषं तमहं भजामि। यस्यैकनिश्वसितकालमतावलम्ब्य जीवन्ति लोमविलजा जगदण्डनाथा विष्णोर्महान् स हि यस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि। आस्मान् यताश्मकलेषु निजेषु तेज स्वीयं कियत् प्रकटयत्यपि त्वद्यदत्र ब्रह्माय एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि। यत्पादपल्लवयुगं विनिधाय कुम्भ द्वन्द्वे प्रणामसमये सगणाधिराज विघ्नान् विहन्तुमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि। अग्निर्मही गगनमम्बुमरुदिशश्च कालस्ततात्ममनसीति जगत्त्रयाणि यस्माद्भवन्ति विभवन्ति विशन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि। यच्चक्षुरेश सविता सकलग्रहाणां राजा समस्तसुरमूर्तिरशेषतेजा यस्याज्ञया भ्रमति संवृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि। धर्मोत्पापनिचया श्रुतयस्तपांसि ब्रह्मादिकीटपतगावधयश्च जीवा यदत्तमात्रविभवा प्रकटप्रभावा गोविन्द
गोविन्दमादिपुरुषं तमहं भजामि। यस्मिन्द्रगोपमथवेन्द्रमहोस्वकर्मा बन्धानुरूपफलभाजनमातनोति। कर्माणि निर्दहति किन्तु च भक्तिभाजां गोविन्दमादिपुरुषं तमहं भजामि। यं क्रोधकामत्सहजप्रणयादिभीति वात्सल्यमोहगुरुगौरवसेव्यभावै सचिन्त्य तस्य सदृशीं तनुमापुरेते गोविन्दमादिपुरुषं तमहं भजामि। श्रिया कान्ता कान्त परमपुरुष कल्पतरवो द्रुमा भूमिश्चिन्तामणिगणमयी तोयममृतं कथागानं नाट्यं गगनमपि वंशी प्रियसखी चिदानन्दज्योति परमपि तदास्वाद्यमपि च स यत्र क्षीराब्धिस्रवति सुरभिभ्यश्च सुमहान् निमेषार्धाख्यो वा व्रजति न यत्रापि समयः भजे श्वेतद्वीपं तमामिह गोलोकमिति यम् वेदान्तस्ते सन्त क्षितिविरलचारा कतिपये।